श्रीदत्त अनसूयासुत अत्रिपुत्रो ऋषिवरः ऋषिवंशो जटाधारी चिरायुर्वेश दिगंबरः अमोघरूपः भिक्षुश्च सिंहशृङ्गनिवासी च व्याघ्ररूपः सदा रम्य नमो द्वादश नामने। वाक्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिशिद्वाही उद्धारो मुक्तिदायकः नित्यमुक्तो गुरुरूप श्वापदारि सुखावहः इति 12 नामानि 24 सर्वशः। इति चिन्तामणि स्तोत्रम् अत्रिसुत्तमहात्मनः 24 पाठेन अत्रिपुत्रो भवेद्वशी। शुक्रकृते स्नाने एकाग्रमनसा पठेत् आवर्तेन सहस्रेण लभते वाञ्छितं फलम्। वाक्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिशिद्वाही उद्धारो मुक्तिदायकः नित्यमुक्तो गुरुरूप श्वापदारि सुखावः इति 12 नामानि 24 सर्वशः। इति चिन्तामणि स्तोत्रम् अत्रिसुत्तमहात्मनः 24 पाठेन अत्रिपुत्रो भवेद्वशी। श्रीदत्त अनसूयासुतः अत्रिपुत्रो ऋषिवरः ऋषिवंशो जटाधारी चिरायुर्वेश दिगंबर अमोघरूपः भिक्षुश्च सिंहशृङ्गनिवासी च व्याघ्ररूपः सदा रम्य नमो 12 नामने। वाग्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिशिद्वाही उद्धारो मुक्तिदायक नित्यमुक्तो गुरुरूपः श्वापदारि सुखावः इति 12 नामानि 24 सर्वशः। इति चिन्तामणि स्तोत्रम् अत्रिसुत्तमहात्मनः 24 पाठेन अत्रिपुत्रो भवेद्वशी। दिने शुक्रकृते स्नाने एकाग्रमनसा पठेत् आवर्तेन सहस्रेण लभते वाञ्छितं फलम्। दिने शुक्रकृते स्नाने एकाग्रमनसा पठेत् आवर्तेन सहस्रेण लभते वाञ्छितं फलम्। वाग्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटन पिशिद्वाही उद्धारो मुक्तिदायकः। वाग्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटन पिशिद्वाही उद्धारो मुक्तिदायकः। वाग्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटन पिशिद्वाही उद्धारो मुक्तिदायकः। श्रीदत्त अनसूयासुत अत्रिपुत्रो ऋषिवरः ऋषिवंशो जटाधारी चिरायुर्वेश दिगंबरः अमोघरूपः भिक्षुश्च सिंहशृङ्गनिवासी च व्याघ्ररूपः सदा रम्य नमो 12 नामने।
सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिशिद्वा हि उद्धारो मुक्तिदायकः नित्यमुक्तो गुरुरूप श्वापदारि सुखावहः इति 12 नामानि 24 सर्वशः इति चिन्तामणिस्तोत्रम् अत्रिसुत्तमहात्मनः 24 पाठेन अत्रिपुत्रो भवेद्वशी शुक्रकृते स्नाने एकाग्रमनसा पठेत् आवर्तेन सहस्रेण लभते वाञ्छितं फलम् वाक्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिशिद्वा हि उद्धारो मुक्तिदायकः नित्यमुक्तो गुरुरूप श्वापदारि सुखावः इति 12 नामानि 24 सर्वशः इति चिन्तामणिस्तोत्रम् अत्रिसुत्तमहात्मनः 24 पाठेन अत्रिपुत्रो भवेद्वशी श्रीदत्त अनसूयासुत अत्रिपुत्रो ऋषिवरः ऋषिवंशो जटाधारी चिरायुर्वेश दिगम्बरः अमोघरूपः भिक्षुश्च सिंहशृङ्गनिवासी च व्याघ्ररूपः सदा रम्य नमो 12 नामने वाक्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिशिद्वा हि उद्धारो मुक्तिदायकः नित्यमुक्तो गुरुरूप श्वापदारि सुखावहः इति 12 नामानि 24 सर्वशः इति चिन्तामणिस्तोत्रम् अत्रिसुत्तमहात्मनः 24 पाठेन अत्रिपुत्रो भवेद्वशी शुक्रकृते स्नाने एकाग्रमनसा पठेत् आवर्तेन सहस्रेण लभते वाञ्छितं फलम् वाक्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिशिद्वा हि उद्धारो मुक्तिदायकः नित्यमुक्तो गुरुरूप श्वापदारि सुखावः इति 12 नामानि 24 सर्वशः इति चिन्तामणिस्तोत्रम् अत्रिसुत्तमहात्मनः 24 पाठेन अत्रिपुत्रो भवेद्वशी श्रीदत्त अनसूयासुतः अत्रिपुत्रो ऋषिवरः ऋषिवंशो जटाधारी चिरायुर्वेश दिगम्बर अमोघरूपः भिक्षुश्च सिंहशृङ्गनिवासी च व्याघ्ररूपः सदा रम्य नमो 12 नामने वाग्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिशिद्वा हि उद्धारो मुक्तिदायकः नित्यमुक्तो
गुरुरूपः श्वापदारी सुखावः इति 12 नामानि चतुर्विंशतिः सर्वशः इति चिन्तामणिस्तोत्रम् अत्रिसुत्तं महात्मनः 24 पाठेन अत्रिपुत्रो भवेद्वशी दिने शुक्रकृते स्नाने एकाग्रमनसा पठेत् आवर्तेन सहस्रेण लभते वाञ्छितं फलम् दिने शुक्रकृते स्नाने एकाग्रमनसा पठेत् आवर्तेन सहस्रेण लभते वाञ्छितं फलम् वाग्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनपिशिद्वाही उद्धारो मुक्तिदायकः वाग्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनपिशिद्वाही उद्धारो मुक्तिदायकः वाग्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनपिशिद्वाही उद्धारो मुक्तिदायकः श्रीदत्त अनसूयासुत अत्रिपुत्रो ऋषिवरः ऋषिवंशो जदाधारी चिरायुर्वेश दिगम्बरः अमोघरूपः भिक्षुश्च सिंहशृङ्गनिवासी च व्याघ्ररूपः सदा रम्य नमो 12 नामने वाग्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिशिद्वाही उद्धारो मुक्तिदायकः नित्यमुक्तो गुरुरूपः श्वापदारी सुखावहः इति 12 नामानि 24 सर्वशः इति चिन्तामणिस्तोत्रम् अत्रिसुत्तमहात्मनः 24 पाठेन अत्रिपुत्रो भवेद्वशी शुक्रकृते स्नाने एकाग्रमनसा पठेत् आवर्तेन सहस्रेण लभते वाञ्छितं फलम् वाग्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिशिद्वाही उद्धारो मुक्तिदायकः नित्यमुक्तो गुरुरूप श्वापदारी सुखावः इति 12 नामानि 24 सर्वशः इति चिन्तामणिस्तोत्रम् अत्रिसुत्तमहात्मनः 24 पाठेन अत्रिपुत्रो भवेद्वशी श्रीदत्त अनसूयासुत अत्रिपुत्रो ऋषिवरः ऋषिवंशो जदाधारी चिरायुर्वेश दिगम्बरः अमोघरूपः भिक्षुश्च सिंहशृङ्गनिवासी च व्याघ्ररूपः सदा रम्य नमो 12 नामने वाग्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिशिद्वाही उद्धारो मुक्तिदायकः नित्यमुक्तो गुरुरूपः श्वापदारी सुखावहः इति
इति 12 नामानि चतुर्विंशति सर्वशः इति चिन्तामणिस्तोत्रम् अत्रिसुत्तमहात्मनः चतुर्विंशति पाठेन अत्रिपुत्रो भवेद्वशी शुक्रकृते स्नाने एकाग्रमनसा पठेत् आवर्तेन सहस्रेण लभते वाञ्छितं फलम् वाक्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिशिद्वाही उद्धारो मुक्तिदायकः नित्यमुक्तो गुरुरूप श्वापदारी सुखावः इति 12 नामानि चतुर्विंशति सर्वशः इति चिन्तामणिस्तोत्रम् अत्रिसुत्तमहात्मनः चतुर्विंशति पाठेन अत्रिपुत्रो भवेद्वशी श्रीदत्त अनसूयासुतः त्रिपुत्रो ऋषिवरः ऋषिवंशो जटाधारी चिरायुर्वेश दिगम्बर अमोघरूपः भिक्षुश्च सिंहशृङ्गनिवासी च व्याघ्ररूपः सदा रम्य नमो 12 नामने वाग्वरदः सत्यवादी ब्रह्मचारी सदा गूढ नित्याटनः पिशिद्वाही उद्धारो मुक्तिदायक नित्यमुक्तो गुरुरूपः श्वापदारी सुखावः इति 12 नामानि चतुर्विंशतिः सर्वशः इति चिन्तामणिस्तोत्रम् अत्रिसुत्तमहात्मनः चतुर्विंशति पाठेन अत्रिपुत्रो भवेद्वशी दिने शुक्रकृते स्नाने एकाग्रमनसा पठेत् आवर्तेन सहस्रेण लभते वाञ्छितं फलम् दिने शुक्रकृते स्नाने एकाग्रमनसा पठेत् आवर्तेन सहस्रेण लभते वाञ्छितं फलम् वाग्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटन पिशिद्वाही उद्धारो मुक्तिदायकः वाग्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटन पिशिद्वाही उद्धारो मुक्तिदायकः वाग्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटन पिशिद्वाही उद्धारो मुक्तिदायकः श्रीदत्त अनसूयासुत अत्रिपुत्रो ऋषिवरः ऋषिवंशो जटाधारी चिरायुर्वेश दिगम्बरः अमोघरूपः भिक्षुश्च सिंहशृङ्गनिवासी च व्याघ्ररूपः सदा रम्य नमो 12 नामने वाक्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिशिद्वाही उद्धारो मुक्तिदायकः नित्यमुक्तो गुरुरूप श्वापदारी सुखावहः इति 12 नामानि चतुर्विंशति सर्वशः इति चिन्तामणिस्तोत्रम् अत्रिसुत्तमहात्मनः चतुर्विंशति पाठेन अत्रिपुत्रो भवेद्वशी
एकाग्रमनसा पठेत् आवर्तेन सहस्रेण लभते वाञ्छितं फलम् वाक्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिशिद्वा हि उद्धारो मुक्तिदायकः नित्यमुक्तो गुरुरूप श्वापदारी सुखावः इति 12 नामानि 24 सर्वशः इति चिन्तामणिस्तोत्रम् अत्रिसुत्तमहात्मनः 24 पाठेन अत्रिपुत्रो भवेद्वशी श्रीदत्त अनसूयासुत अत्रिपुत्रो ऋषिवरः ऋषिवंशो जटाधारी चिरायुर्वेश दिगम्बरः अमोघरूपः भिक्षुश्च सिंहशृङ्गनिवासी च व्याघ्ररूपः सदा रम्य नमो 12 नामने वाक्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिशिद्वा हि उद्धारो मुक्तिदायकः नित्यमुक्तो गुरुरूप श्वापदारी सुखावहः इति 12 नामानि 24 सर्वशः इति चिन्तामणिस्तोत्रम् अत्रिसुत्तमहात्मनः 24 पाठेन अत्रिपुत्रो भवेद्वशी शुक्रकृते स्नाने एकाग्रमनसा पठेत् आवर्तेन सहस्रेण लभते वाञ्छितं फलम् वाक्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिशिद्वा हि उद्धारो मुक्तिदायकः नित्यमुक्तो गुरुरूप श्वापदारी सुखावः इति 12 नामानि 24 सर्वशः इति चिन्तामणिस्तोत्रम् अत्रिसुत्तमहात्मनः 24 पाठेन अत्रिपुत्रो भवेद्वशी श्रीदत्त अनसूयासुतः अत्रिपुत्रो ऋषिवरः ऋषिवंशो जटाधारी चिरायुर्वेश दिगम्बर अमोघरूपः भिक्षुश्च सिंहशृङ्गनिवासी च व्याघ्ररूपः सदा रम्य नमो 12 नामने वाग्वरदः सत्यवादी ब्रह्मचारी सदा गूढ नित्याटनः पिशिद्वा हि उद्धारो मुक्तिदायक नित्यमुक्तो गुरुरूपः श्वापदारी सुखावः इति 12 नामानि 24 सर्वशः इति चिन्तामणिस्तोत्रम् अत्रिसुत्तमहात्मनः 24 पाठेन अत्रिपुत्रो भवेद्वशी दिने शुक्रकृते स्नाने एकाग्रमनसा पठेत् आवर्तेन सहस्रेण लभते वाञ्छितं फलम् दिने शुक्रकृते स्नाने एकाग्रमनसा पठेत् आवर्तेन सहस्रेण लभते वाञ्छितं फलम् वाग्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटन
पिषिद्वा हि उद्धारो मुक्तिदायकः ॐ वाक्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिषिद्वा हि उद्धारो मुक्तिदायकः ॐ वाक्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिषिद्वा हि उद्धारो मुक्तिदायकः श्रीदत्त अनसूयासुत अत्रिपुत्रो ऋषिवरः ऋषिवंशो जदाधारी चिरायुर्वेश दिगम्बरः अमोघरूपः भिक्षुश्च सिंहशृङ्गनिवासी च व्याघ्ररूपः सदा रम्य नमो द्वादश नामने वाक्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिषिद्वा हि उद्धारो मुक्तिदायकः नित्यमुक्तो गुरुरूप श्वापदारि सुखावहः इति 12 नामानि 24 सर्वशः इति चिन्तामणिस्तोत्रम् अत्रिसुत्तमहात्मनः 24 पाठेन अत्रिपुत्रो भवेद्वशी शुक्रकृते स्नाने एकाग्रमनसा पठेत् आवर्तेन सहस्रेण लभते वाञ्छितं फलम् वाक्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिषिद्वा हि उद्धारो मुक्तिदायकः नित्यमुक्तो गुरुरूप श्वापदारि सुखावः इति 12 नामानि 24 सर्वशः इति चिन्तामणिस्तोत्रम् अत्रिसुत्तमहात्मनः 24 पाठेन अत्रिपुत्रो भवेद्वशी श्रीदत्त अनसूयासुत अत्रिपुत्रो ऋषिवरः ऋषिवंशो जदाधारी चिरायुर्वेश दिगम्बरः अमोघरूपः भिक्षुश्च सिंहशृङ्गनिवासी च व्याघ्ररूपः सदा रम्य नमो 12 नामने वाक्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिषिद्वा हि उद्धारो मुक्तिदायकः नित्यमुक्तो गुरुरूप श्वापदारि सुखावहः इति 12 नामानि 24 सर्वशः इति चिन्तामणिस्तोत्रम् अत्रिसुत्तमहात्मनः 24 पाठेन अत्रिपुत्रो भवेद्वशी शुक्रकृते स्नाने एकाग्रमनसा पठेत् आवर्तेन सहस्रेण लभते वाञ्छितं फलम् वाक्वरदः सत्यवादी
सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिशिद्वा हि उद्धारो मुक्तिदायकः नित्यमुक्तो गुरुरूप श्वापदारी सुखावः इति 12 नामानि 24 सर्वशः इति चिन्तामणिस्तोत्रम् अत्रिसुत्तमहात्मनः 24 पाठेन अत्रिपुत्रो भवेद्वशी श्रीदत्तानसूयासुतः अत्रिपुत्रो ऋषिवरः ऋषिवंशो जटाधारी चिरायुर्वेश दिगम्बर अमोघरूपः भिक्षुश्च सिंहशृङ्गनिवासी च व्याघ्ररूपः सदा रम्य नमो 12 नामने गो वाग्वरदः सत्यवादी ब्रह्मचारी सदा गूढ नित्याटनः पिशिद्वा हि उद्धारो मुक्तिदायक नित्यमुक्तो गुरुरूपः श्वापदारी सुखावः इति 12 नामानि 24 सर्वशः इति चिन्तामणिस्तोत्रम् अत्रिसुत्तं महात्मनः 24 पाठेन अत्रिपुत्रो भवेद्वशी दिने शुक्रकृते स्नाने एकाग्रमनसा पठेत् आवर्तेन सहस्रेण लभते वाञ्छितं फलम् दिने शुक्रकृते स्नाने एकाग्रमनसा पठेत् आवर्तेन सहस्रेण लभते वाञ्छितं फलम् वाग्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटन पिशिद्वा हि उद्धारो मुक्तिदायकः वाग्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटन पिशिद्वा हि उद्धारो मुक्तिदायकः वाग्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटन पिशिद्वा हि उद्धारो मुक्तिदायकः श्रीदत्त अनसूयासुत अत्रिपुत्रो ऋषिवरः ऋषिवंशो जटाधारी चिरायुर्वेश दिगम्बरः अमोघरूपः भिक्षुश्च सिंहशृङ्गनिवासी च व्याघ्ररूपः सदा रम्य नमो 12 नामने वाग्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिशिद्वा हि उद्धारो मुक्तिदायकः नित्यमुक्तो गुरुरूप श्वापदारी सुखावहः इति 12 नामानि 24 सर्वशः इति चिन्तामणिस्तोत्रम् अत्रिसुत्तमहात्मनः 24 पाठेन अत्रिपुत्रो भवेद्वशी शुक्रकृते स्नाने एकाग्रमनसा पठेत् आवर्तेन सहस्रेण लभते वाञ्छितं फलम् वाग्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिशिद्वा हि उद्धारो मुक्तिदायकः नित्यमुक्तो गुरुरूप श्वापदारी सुखावः इति 12 नामानि 24 सर्वशः
अत्रिपुत्रो ऋषिवरः ऋषिवंशो जदाधारी चिरायुर्वेश दिगम्बरः अमोघरूपः भिक्षुश्च सिंहशृङ्गनिवासी च व्याघ्ररूपः सदा रम्य नमो द्वादश नामने वाक्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिशिद्वाही उद्धारो मुक्तिदायकः नित्यमुक्तो गुरुरूप श्वापदारि सुखावहः इति 12 नामानि 24 सर्वशः इति चिन्तामणिस्तोत्रम् अत्रिसुत्तमहात्मनः 24 पाठेन अत्रिपुत्रो भवेद्वशी शुक्रकृते स्नाने एकाग्रमनसा पठेत् आवर्तेन सहस्रेण लभते वाञ्छितं फलम् वाक्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिशिद्वाही उद्धारो मुक्तिदायकः नित्यमुक्तो गुरुरूप श्वापदारि सुखावः इति 12 नामानि 24 सर्वशः इति चिन्तामणिस्तोत्रम् अत्रिसुत्तमहात्मनः 24 पाठेन अत्रिपुत्रो भवेद्वशी श्रीदत्तानसूयासुतः अत्रिपुत्रो ऋषिवरः ऋषिवंशो जटाधारी चिरायुर्वेश दिगम्बर अमोघरूपः भिक्षुश्च सिंहशृङ्गनिवासी च व्याघ्ररूपः सदा रम्य नमो 12 नामने वाग्वरदः सत्यवादी ब्रह्मचारी सदा गूढ नित्याटनः पिशिद्वाही उद्धारो मुक्तिदायक नित्यमुक्तो गुरुरूपः श्वापदारि सुखावः इति 12 नामानि 24 सर्वशः इति चिन्तामणिस्तोत्रम् अत्रिसुत्तमहात्मनः 24 पाठेन अत्रिपुत्रो भवेद्वशी दिने शुक्रकृते स्नाने एकाग्रमनसा पठेत् आवर्तेन सहस्रेण लभते वाञ्छितं फलम् दिने शुक्रकृते स्नाने एकाग्रमनसा पठेत् आवर्तेन सहस्रेण लभते वाञ्छितं फलम् वाग्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटन पिशिद्वाही उद्धारो मुक्तिदायकः वाग्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटन पिशिद्वाही उद्धारो मुक्तिदायकः वाग्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटन पिशिद्वाही उद्धारो मुक्तिदायकः श्रीदत्तानसूयासुत अत्रिपुत्रो ऋषिवरः ऋषिवंशो जटाधारी चिरायुर्वेश दिगम्बरः अमोघरूपः भिक्षुश्च सिंहशृङ्गनिवासी च व्याघ्ररूपः सदा रम्य नमो 12 नामने
सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिशिद्वा हि उद्धारो मुक्तिदायकः नित्यमुक्तो गुरुरूप श्वापदारि सुखावहः इति 12 नामानि 24 सर्वशः इति चिन्तामणि स्तोत्रम् अत्रिसुत्तमहात्मनः 24 पाठेन अत्रिपुत्रो भवेद्वशी शुक्रकृते स्नाने एकाग्रमनसा पठेत् आवर्तेन सहस्रेण लभते वाञ्छितं फलम् वाक्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिशिद्वा हि उद्धारो मुक्तिदायकः नित्यमुक्तो गुरुरूप श्वापदारि सुखावः इति 12 नामानि 24 सर्वशः इति चिन्तामणि स्तोत्रम् अत्रिसुत्तमहात्मनः 24 पाठेन अत्रिपुत्रो भवेद्वशी श्रीदत्त अनसूयासुत अत्रिपुत्रो ऋषिवरः ऋषिवंशो जटाधारी चिरायुर्वेश दिगम्बरः अमोघरूपः भिक्षुश्च सिंहशृङ्गनिवासी च व्याघ्ररूपः सदा रम्य नमो 12 नामने वाक्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिशिद्वा हि उद्धारो मुक्तिदायकः नित्यमुक्तो गुरुरूप श्वापदारि सुखावहः इति 12 नामानि 24 सर्वशः इति चिन्तामणि स्तोत्रम् अत्रिसुत्तमहात्मनः 24 पाठेन अत्रिपुत्रो भवेद्वशी शुक्रकृते स्नाने एकाग्रमनसा पठेत् आवर्तेन सहस्रेण लभते वाञ्छितं फलम् वाक्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिशिद्वा हि उद्धारो मुक्तिदायकः नित्यमुक्तो गुरुरूप श्वापदारि सुखावः इति 12 नामानि 24 सर्वशः इति चिन्तामणि स्तोत्रम् अत्रिसुत्तमहात्मनः 24 पाठेन अत्रिपुत्रो भवेद्वशी श्रीदत्त अनसूयासुतः अत्रिपुत्रो ऋषिवरः ऋषिवंशो जटाधारी चिरायुर्वेश दिगम्बर अमोघरूपः भिक्षुश्च सिंहशृङ्गनिवासी च व्याघ्ररूपः सदा रम्य नमो 12 नामने वाग्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिशिद्वा हि उद्धारो मुक्तिदायकः
नित्यमुक्तो गुरुरूपः श्वापदारी सुखावः इति 12 नामानि चतुर्विंशतिः सर्वशः इति चिन्तामणिस्तोत्रम् अत्रिसुत्तं महात्मनः 24 पाठेन अत्रिपुत्रो भवेद्वशी दिने शुक्रकृते स्नाने एकाग्रमनसा पठेत् आवर्तेन सहस्रेण लभते वाञ्छितं फलम् दिने शुक्रकृते स्नाने एकाग्रमनसा पठेत् आवर्तेन सहस्रेण लभते वाञ्छितं फलम् वाग्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनपिशिद्वाही उद्धारो मुक्तिदायकः वाग्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनपिशिद्वाही उद्धारो मुक्तिदायकः वाग्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनपिशिद्वाही उद्धारो मुक्तिदायकः श्रीदत्त अनसूयासुत अत्रिपुत्रो ऋषिवरः ऋषिवंशो जदाधारी चिरायुर्वेश दिगम्बरः अमोघरूपः भिक्षुश्च सिंहशृङ्गनिवासी च व्याघ्ररूपः सदा रम्य नमो 12 नामने वाक्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिशिद्वाही उद्धारो मुक्तिदायकः नित्यमुक्तो गुरुरूपः श्वापदारी सुखावहः इति 12 नामानि 24 सर्वशः इति चिन्तामणिस्तोत्रम् अत्रिसुत्तमहात्मनः 24 पाठेन अत्रिपुत्रो भवेद्वशी शुक्रकृते स्नाने एकाग्रमनसा पठेत् आवर्तेन सहस्रेण लभते वाञ्छितं फलम् वाग्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिशिद्वाही उद्धारो मुक्तिदायकः नित्यमुक्तो गुरुरूप श्वापदारी सुखावः इति 12 नामानि 24 सर्वशः इति चिन्तामणिस्तोत्रम् अत्रिसुत्तमहात्मनः 24 पाठेन अत्रिपुत्रो भवेद्वशी श्रीदत्त अनसूयासुत अत्रिपुत्रो ऋषिवरः ऋषिवंशो जदाधारी चिरायुर्वेश दिगम्बरः अमोघरूपः भिक्षुश्च सिंहशृङ्गनिवासी च व्याघ्ररूपः सदा रम्य नमो 12 नामने वाक्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिशिद्वाही उद्धारो मुक्तिदायकः नित्यमुक्तो गुरुरूपः श्वापदारी सुखावहः
द्वादशनामानि चतुर्विंशति सर्वशः इति चिन्तामणिस्तोत्रम् अत्रिसुत्तमहात्मनः चतुर्विंशति पाठेन अत्रिपुत्रो भवेद्वशी शुक्रकृते स्नाने एकाग्रमनसा पठेत् आवर्तेन सहस्रेण लभते वाञ्छितं फलम् वाक्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिशिद्वाहि उद्धारो मुक्तिदायकः नित्यमुक्तो गुरुरूप श्वापदारी सुखावः इति द्वादशनामानि चतुर्विंशति सर्वशः इति चिन्तामणिस्तोत्रम् अत्रिसुत्तमहात्मनः चतुर्विंशति पाठेन अत्रिपुत्रो भवेद्वशी श्रीदत्तानसूयासुतः त्रिपुत्रो ऋषिवरः ऋषिवंशो जटाधारी चिरायुर्वेश दिगम्बर अमोघरूपः भिक्षुश्च सिंहशृङ्गनिवासी च व्याघ्ररूपः सदा रम्य नमो द्वादशनामने गो वाग्वरदः सत्यवादी ब्रह्मचारी सदा गूढ नित्याटनः पिशिद्वाहि उद्धारो मुक्तिदायक नित्यमुक्तो गुरुरूपः श्वापदारी सुखावः इति द्वादशनामानि चतुर्विंशतिः सर्वशः इति चिन्तामणिस्तोत्रम् अत्रिसुत्तमहात्मनः चतुर्विंशति पाठेन अत्रिपुत्रो भवेद्वशी दिने शुक्रकृते स्नाने एकाग्रमनसा पठेत् आवर्तेन सहस्रेण लभते वाञ्छितं फलम् दिने शुक्रकृते स्नाने एकाग्रमनसा पठेत् आवर्तेन सहस्रेण लभते वाञ्छितं फलम् वाग्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटन पिशिद्वाहि उद्धारो मुक्तिदायकः वाग्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटन पिशिद्वाहि उद्धारो मुक्तिदायकः वाग्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटन पिशिद्वाहि उद्धारो मुक्तिदायकः श्रीदत्तानसूयासुत अत्रिपुत्रो ऋषिवरः ऋषिवंशो जटाधारी चिरायुर्वेश दिगम्बरः अमोघरूपः भिक्षुश्च सिंहशृङ्गनिवासी च व्याघ्ररूपः सदा रम्य नमो द्वादशनामने वाक्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिशिद्वाहि उद्धारो मुक्तिदायकः नित्यमुक्तो गुरुरूप श्वापदारी सुखावहः इति द्वादशनामानि चतुर्विंशति सर्वशः इति चिन्तामणिस्तोत्रम् अत्रिसुत्तमहात्मनः चतुर्विंशति पाठेन अत्रिपुत्रो भवेद्वशी
शुक्रकृते स्नाने एकाग्रमनसा पठेत् आवर्तेन सहस्रेण लभते वाञ्छितं फलम् वाक्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिशिद्वा हि उद्धारो मुक्तिदायकः नित्यमुक्तो गुरुरूप श्वापदारि सुखावः इति 12 नामानि 24 सर्वशः इति चिन्तामणिस्तोत्रम् अत्रिसुत्तमहात्मनः 24 पाठेन अत्रिपुत्रो भवेद्वशी श्रीदत्त अनसूयासुत अत्रिपुत्रो ऋषिवरः ऋषिवंशो जटाधारी चिरायुर्वेश दिगम्बरः अमोघरूपः भिक्षुश्च सिंहशृङ्गनिवासी च व्याघ्ररूपः सदा रम्य नमो 12 नामने वाक्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिशिद्वा हि उद्धारो मुक्तिदायकः नित्यमुक्तो गुरुरूप श्वापदारि सुखावहः इति 12 नामानि 24 सर्वशः इति चिन्तामणिस्तोत्रम् अत्रिसुत्तमहात्मनः 24 पाठेन अत्रिपुत्रो भवेद्वशी शुक्रकृते स्नाने एकाग्रमनसा पठेत् आवर्तेन सहस्रेण लभते वाञ्छितं फलम् वाक्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिशिद्वा हि उद्धारो मुक्तिदायकः नित्यमुक्तो गुरुरूप श्वापदारि सुखावः इति 12 नामानि 24 सर्वशः इति चिन्तामणिस्तोत्रम् अत्रिसुत्तमहात्मनः 24 पाठेन अत्रिपुत्रो भवेद्वशी श्रीदत्त अनसूयासुतः अत्रिपुत्रो ऋषिवरः ऋषिवंशो जटाधारी चिरायुर्वेश दिगम्बर अमोघरूपः भिक्षुश्च सिंहशृङ्गनिवासी च व्याघ्ररूपः सदा रम्य नमो 12 नामने वाग्वरदः सत्यवादी ब्रह्मचारी सदा गूढ नित्याटनः पिशिद्वा हि उद्धारो मुक्तिदायक नित्यमुक्तो गुरुरूपः श्वापदारि सुखावः इति 12 नामानि 24 सर्वशः इति चिन्तामणिस्तोत्रम् अत्रिसुत्तमहात्मनः 24 पाठेन अत्रिपुत्रो भवेद्वशी दिने शुक्रकृते स्नाने एकाग्रमनसा पठेत् आवर्तेन सहस्रेण लभते वाञ्छितं फलम् दिने शुक्रकृते स्नाने एकाग्रमनसा पठेत् आवर्तेन सहस्रेण लभते वाञ्छितं फलम् वाग्वरदः सत्यवादी ब्रह्मचारी
ब्रह्मचारी सदा गूढः नित्याटनपि शिद्वा हि उद्धारो मुक्तिदायकः ॐ वाक्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनपि शिद्वा हि उद्धारो मुक्तिदायकः ॐ वाक्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनपि शिद्वा हि उद्धारो मुक्तिदायकः श्रीदत्त अनसूयासुत अत्रिपुत्रो ऋषिवरः ऋषिवंशो जदाधारी चिरायुर्वेश दिगम्बरः अमोघरूपः भिक्षुश्च सिंहशृङ्गनिवासी च व्याघ्ररूपः सदा रम्य नमो द्वादश नामने वाक्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिशिद्वा हि उद्धारो मुक्तिदायकः नित्यमुक्तो गुरुरूपः श्वापदारि सुखावहः इति 12 नामानि 24 सर्वशः इति चिन्तामणिस्तोत्रम् अत्रिसुत्तमहात्मनः 24 पाठेन अत्रिपुत्रो भवेद्वशी शुक्रकृते स्नाने एकाग्रमनसा पठेत् आवर्तेन सहस्रेण लभते वाञ्छितं फलम् वाक्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिशिद्वा हि उद्धारो मुक्तिदायकः नित्यमुक्तो गुरुरूप श्वापदारि सुखावः इति 12 नामानि 24 सर्वशः इति चिन्तामणिस्तोत्रम् अत्रिसुत्तमहात्मनः 24 पाठेन अत्रिपुत्रो भवेद्वशी श्रीदत्त अनसूयासुत अत्रिपुत्रो ऋषिवरः ऋषिवंशो जदाधारी चिरायुर्वेश दिगम्बरः अमोघरूपः भिक्षुश्च सिंहशृङ्गनिवासी च व्याघ्ररूपः सदा रम्य नमो 12 नामने वाक्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिशिद्वा हि उद्धारो मुक्तिदायकः नित्यमुक्तो गुरुरूपः श्वापदारि सुखावहः इति 12 नामानि 24 सर्वशः इति चिन्तामणिस्तोत्रम् अत्रिसुत्तमहात्मनः 24 पाठेन अत्रिपुत्रो भवेद्वशी शुक्रकृते स्नाने एकाग्रमनसा पठेत् आवर्तेन सहस्रेण लभते वाञ्छितं फलम्
वाक्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिशिद्वाहि उद्धारो मुक्तिदायकः नित्यमुक्तो गुरुरूप श्वापदारी सुखावः इति 12 नामानि 24 सर्वशः इति चिन्तामणिस्तोत्रम् अत्रिसुत्तमहात्मनः 24 पाठेन अत्रिपुत्रो भवेद्वशी श्रीदत्तानसूयासुतः त्रिपुत्रो ऋषिवरः ऋषिवंशो जटाधारी चिरायुर्वेश दिगम्बर अमोघरूपः भिक्षुश्च सिंहशृङ्गनिवासी च व्याघ्ररूपः सदा रम्य नमो 12 नामने गो वाग्वरदः सत्यवादी ब्रह्मचारी सदा गूढ नित्याटनः पिशिद्वाहि उद्धारो मुक्तिदायक नित्यमुक्तो गुरुरूपः श्वापदारी सुखावः इति 12 नामानि 24 सर्वशः इति चिन्तामणिस्तोत्रम् अत्रिसुत्तमहात्मनः 24 पाठेन अत्रिपुत्रो भवेद्वशी दिने शुक्रकृते स्नाने एकाग्रमनसा पठेत् आवर्तेन सहस्रेण लभते वाञ्छितं फलम् दिने शुक्रकृते स्नाने एकाग्रमनसा पठेत् आवर्तेन सहस्रेण लभते वाञ्छितं फलम् ओ वाग्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटन पिशिद्वाहि उद्धारो मुक्तिदायकः ओ वाक्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटन पिशिद्वाहि उद्धारो मुक्तिदायकः ओ वाक्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटन पिशिद्वाहि उद्धारो मुक्तिदायकः श्रीदत्तानसूयासुत अत्रिपुत्रो ऋषिवरः ऋषिवंशो जटाधारी चिरायुर्वेश दिगम्बरः अमोघरूपः भिक्षुश्च सिंहशृङ्गनिवासी च व्याघ्ररूपः सदा रम्य नमो 12 नामने वाक्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिशिद्वाहि उद्धारो मुक्तिदायकः नित्यमुक्तो गुरुरूप श्वापदारी सुखावहः इति 12 नामानि 24 सर्वशः इति चिन्तामणिस्तोत्रम् अत्रिसुत्तमहात्मनः 24 पाठेन अत्रिपुत्रो भवेद्वशी शुक्रकृते स्नाने एकाग्रमनसा पठेत् आवर्तेन सहस्रेण लभते वाञ्छितं फलम् वाग्वरदः सत्यवादी ब्रह्मचारी सदा गूढः नित्याटनः पिशिद्वाहि उद्धारो मुक्तिदायकः नित्यमुक्तो गुरुरूप श्वापदारी सुखावः इति 12 नामानि 24 सर्वशः